य नमः ॐ कृतिने नमः ॐ शुक्लदीपाय नमः ॐ सुखनिदये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिज्ञाय नमः ॐ महागणपतये महा नमः महा, ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजठराय नमः ॐ हस्मग्रीवाय नमः ॐ महोदराय नमः ॐ मधोत्कटाय नमः ॐ महावीराय नमः ॐ य नमः ॐ प्रज्ञाय नमः ॐ विष्णुकर्त्रे नमः ॐ विघ्नहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ वाक्पतये नमः ॐ शृङ्गारिणे नमः ॐ आश्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शिश्रुकारिणे नमः ॐ शाश्वताय नमः ॐ बलाय नमः ॐ बलोत्ताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ कृष्णे नमः ॐ पुष्करोक्षिप्तवारिणे नमः ॐ अग्रगम्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रगृहे नमः ॐ चामीकारभृगाय नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकर्ते नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ कुमारगुरवे नमः ॐ क्षोभ्याय नमः ॐ पुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कामिने नमः ॐ कपित्थवनप्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणे नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जितमन्मदाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ जायसे नमः ॐ यक्षकिन्नरसेविताय नमः ॐ गङ्गासुधाय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अभीष्टवरदायिने नमः ॐ ज्योतिषे नमः ॐ भक्तनिदये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अभक्ताय नमः ॐ अप्रकृतपरक्राय नमः ॐ सत्यधर्मिणे नमः ॐ सपये नमः ॐ सरसानिदये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्किणिमेकालाय नमः ॐ समस्तदेवतमूर्तये नमः ॐ सहिष्णवे नमः ॐ शततोताय नमः ॐ विघातकारिणे नमः ॐ विश्वदृशे नमः ॐ विश्वरक्षाकृते नमः ॐ कल्याणगुरवे नमः उन्मत्तवेषाय नमः ॐ अपराजिते नमः ॐ समस्तजगदादाराय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ आकन्दचिदचिूपवे नमः ॐ श्रीविघ्नेश्वराय नमः य नमः ॐ विनायकाय नमः ॐ वैमातुराय नमः ॐ विमुकाय नमः ॐ प्रमुखाय नमः ॐ सुमुखाय नमः ॐ सुरारिज्ञाय नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजराय नमः ॐ हस्त्रग्रीवाय नमः ॐ म ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलस्वराय नमः ॐ प्रमादाय नमः ॐ प्रथमाय नमः ॐ प्रज्ञाय नमः ॐ विग्ुकर्ते नमः ॐ विग्ुहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ वाग्पतये नमः ॐ शृङ्गारिणे नमः ॐ आश्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शुश्रुकारिणे नमः ॐ शाश्वताय नमः ॐ बलाय नमः ॐ बलोिताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ कृष्णे नमः ॐ पुष्करोक्षिप्तवारिणे नमः ॐ अग्रगण्याय नमः ॐ अग्रपूजाय नमः ॐ अग्रगामिने नमः ॐ मन्त्रगृहे नमः ॐ चामीकारप्रभाय नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः ॐ सर्वकर्ते नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ कुमारगुरवे नमः ॐ अक्षोभ्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कामिने नमः ॐ कपित्तवनप्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणे नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जितान्मदाय नमः ॐ ऐश्वर्यकारनाय नमः ॐ जायसे नमः ॐ यक्षकिन्नरसेविताय नमः ॐ गङ्गासुधाय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अभीष्टवरदायिने नमः ॐ ज्योतिषे नमः ॐ भक्तनिदये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अवक्ताय नमः ॐ अप्रकृतपरक्राय नमः ॐ सत्यधर्मिणे नमः ॐ सफलये नमः ॐ सरसाबुनिदये नमः ॐ महेशाय नमः ॐ दि्याङ्गाय नमः ॐ मणिमेखालाय नमः मस्तदेवतमूर्तये नमः ॐ सहिष्णवे नमः ॐ शततोय नमः ॐ विघातकारिणे नमः ॐ विश्वदृशे नमः ॐ विश्वरक्षाकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मत्तवेषाय नमः ॐ अपराजिते नमः समस्तजगदाय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ आकन्तचिदचित्रूभवे नमः ॐ श्रीविघ्नेश्वराय नमः ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नाराजाय ॐ शुकाय नमः ॐ कृतिने नमः ॐ शुक्लदीपाय नमः ॐ सुखनिदये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिज्ञाय नमः ॐ महागणपतये नमः ॐ ॐ्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजटराय नमः ॐ हस्टग्रीवाय नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ माय नमः ॐ प्रज्ञाय नमः ॐ विष्णुकर्त्रे नमः ॐ विघ्नहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराट्पतये नमः ॐ श्रीपतये नमः ॐ वाग्पतये नमः ॐ शृङ्गारिणे नमः ॐ आश्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शिश्रुकारिणे नमः ॐ शाश्वताय नमः ॐ बलाय नमः ॐ बलोत्ताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ कृष्णे नमः ॐ पुष्करोक्षिप्तवारिणे नमः ॐ अग्रगम्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकुद्रे नमः ॐ चामीकारप्रभाय नमः ॐ सर्वाय नमः ॐ सर्वोपास्याय नमः सर्वकर्ते नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ कुमारगुरवे नमः ॐ अक्षोभ्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कामिने नमः ॐ प्रियाय नमः ॐ ब्रह्मचारिणे नमः ॐ ब्रह्मरूपिणे नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जितान्मदाय नमः ॐ ऐश्वर्यकारणाय नमः ॐ जायसे नमः ॐ यक्षकिन्नरसेविताय नमः ॐ गङ्गासुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अभीष्टवरदायिने नमः ॐ ज्योतिषे नमः ॐ भक्तनिदये नमः ॐ भावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अव्यक्ताय नमः ॐ अप्रकृतपरक्राय नमः ॐ सत्यधर्मिणे नमः ॐ सपये नमः ॐ सरसाबुनिदये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः ॐ मणिकिङ्किणिमेकालाय नमः ॐ समस्तदेवतमूर्तये नमः ॐ सहिष्णवे नमः ॐ शततोताय नमः ॐ विघातकारिणे नमः ॐ विश्वदृशे नमः ॐ विश्वरक्षाकृते नमः ॐ कल्याणगुरवे नमः उन्मत्तवेषाय नमः ॐ अपराजिते नमः ॐ समस्तजगदाधाराय नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ आकन्तचिदचिूवे नमः ॐ श्रीविघ्नेश्वराय नमः